व्यक्तित्वपरिचयः श्रीनिवास रामानुजन् 87-18-तमे वर्षे डिसेम्बर् 22 दिनाङ्के तमिळुनाडुप्रदेशस्य ईरोड् जनपदे कुम्भकोणं नामके स्थाने जातः अयं भारतस्य एव न विश्वस्य प्रसिद्धः गणितज्ञः आसीत्। सः बाल्यकालात् एव प्रतिभाशाली आसीत्। यावत् विद्यालये शिक्षकः प्रश्नं लिखति स्म तावत् सः तस्य उत्तरम् अपि ददाति स्म। महाविद्यालयस्य समये सः प्रोफेसर् जार्ज् शूब्रिड्ज् महोदयस्य गणितस्य एकं पुस्तकं पठितवान्। तदा आरभ्य एव सः गणितं प्रति समर्पितः जातः। एतस्मात् कारणात् सः अन्येषु विषयेषु अनुत्तीर्णः जातः, तथा च तस्य छात्रवृत्तिः अपि समाप्ता जाता। सः अहर्निशं गणितस्य नूतनसूत्राणां विषये चिन्तयति स्म। किञ्चित् समयानन्तरं सः मद्रास् समुद्रतटे एककार्यं प्राप्तवान्, किन्तु तथापि सः गणितविषये एव चिन्तयति स्म। अस्मिन् एव समये 17 पृष्ठानां तस्य एकः लेखः प्रकाशितः जातः। सः लेखः केम्ब्रिड्ज् विश्वविद्यालयस्य शिक्षकः हार्डी महोदयेन अपि कथमपि प्राप्तः। सः रामानुजनं केम्ब्रिड्ज् विश्वविद्यालयं प्रति आहूतवान्। सः दृष्टवान् यत् रामानुजन् प्रतिभाशाली अस्ति, किन्तु सम्यक् शिक्षण अभावकारणात् लघु लघु बिन्दून् न जानाति। अतः सः रामानुजनस्य विश्वविद्यालये प्रवेशं कारितवान्। इतः एव रामानुजन् स्नातकशिक्षाम् इत्युक्ते BSc प्राप्तवान्। सः केम्ब्रिड्ज् विश्वविद्यालयतः छात्रवृत्तिम् अपि प्राप्तवान्। सः प्रथमः भारतीयः यश्च ततः छात्रवृत्तिं प्राप्तवान्। 19-तमे वर्षे तस्य स्वास्थ्यम् असमीचीनं जातं, तथा च पुनः भारतं प्रति आगतवान्। 20-19-तमे वर्षे सः दिवङ्गतः जातः। सः लेखन्या विना एव गणितस्य प्रश्नान् सरलान् कर्तुं समर्थः आसीत्। तस्य अद्वितीया प्रतिभा विश्वस्य पुरतः विस्मयकारिणी आसीत्, किन्तु दुर्भाग्यस्य वशात् सः शीघ्रमेव एतं संसारं त्यक्तवान्। धन्यवादः।